ह्रस्वः इति सूत्रम्। इदमस्ति खलु? अस्ति इदं न इदम् अलं किल? तस्य अपेक्षा नास्ति। अस्ति वा? नास्ति। इदं प्रवर्तते। हम्बार्थनद्योर्ह्रस्वः। अत्र वार्तिकम् मातुर्मातच्च पुत्रार्थमर्हते इति। मातृशब्दस्य सम्बुद्धौ मातजादेशो भवति। मात्रा पुत्रस्य श्लाघ्यत्वे द्योत्ये। गार्गी माता अस्य गार्गी मातृकः। तस्य संबोधनं हे गार्गी माता। नद्यर्तश्च इति समासान्तस्य अपवादोऽयम्। यत्र तु श्लाघ्यत्वं न द्योत्यं किन्तु स्वरूपकथनमात्रं तत्र कबेव गार्गी मातृका। अत्र अवगतं खलु किमपि तत्र विशेषः? तत्र गार्गी माता यस्य सः इति बहुव्रीहौ कृते गार्गी मातृकः इति रूपं भवति। नद्यर्तश्च इति सूत्रेण कप्पु। परन्तु सम्बुद्धौ तत्र कपं बाधित्वा तत्र मातृशब्दस्य स्थाने मातच् इति आदेशः क्रियते। गार्गी मातच् चकारः इत्संज्ञो लुप्यते। गार्गी माता सु इत्यस्ति तत्र हेङ्घ्रस्वात् सम्बुद्धेरिति सम्बुद्धिलोपः। हे गार्गी माता इति भवति। तदेतत् अयं मातजादेशः मातुर्मातच्च पुत्रार्थमर्हते इति वार्तिकेन विधीयते। वस्तुतः मातॄणां मातच्च पुत्रार्थमर्हते इति वार्तिकम्। मातॄणाम् इति बहुवचनम् आदरार्थं मातुः इत्येव अर्थः। मातुः मातृशब्दस्य स्थाने मातच्च आदेशो भवति कदा पुत्रार्थमर्हते। पुत्रार्थं यदा पुत्रः प्रशंसनीयः प्रशस्तः पुत्रश्चेत् पुत्रस्य प्रशस्त्यर्थं पुत्रः योग्यः इति बोधयितुं तत्र मातुः यदा उपादानं क्रियते तदानीं मातृद्वारा पुत्रस्य श्लाघ्यत्वं भवति। तथा विवक्षा भवति। तदानीं इदानीं गार्गी माता हे गार्गी माता देवदत्ता इत्याह्वाने सति सम्बोधने सति तत्र तव माता प्रशस्ता वर्तते तस्याः यत् प्राशस्त्यं तत् त्वयि वर्तते विद्यते त्वय्यपि मया दृश्यते इत्यर्थः। कौसल्या सुप्रजा माता इति उच्यते खलु। एवं तत्र मात्रा पुत्रस्य श्लाघ्यत्वं द्योत्यते। पुत्रः श्लाघ्यः तदेतत् पुत्रस्य श्लाघ्यत्वं मातृद्वारा आगतं मातुः प्राप्तं। तस्याः मातुः योग्यः पुत्रो भवान् इत्येवं यदा विवक्षा भवति तदा मातुः नाम उपादाय पुत्रस्य प्राशस्त्यं तत्र स्तूयते। तदानीं सम्बुद्धौ मातजादेशो विधीयते। यदा तु ईदृशं श्लाघ्यत्वं न विवक्षितं किन्तु तत्र पितुः नाम न ज्ञायते पिता कै इति न ज्ञायते तदा मातुर्नाम ज्ञायते तदानीं तदेव यत्र तु श्लाघ्यत्वं न द्योत्यं किन्तु स्वरूपमात्रं कथनीयं
तत्र कवेव हे गार्गी मातृका गार्ग्याः पुत्रो भवान् इति मया ज्ञायते तादृशो भवान् इत्येव लभ्यते प्राशस्त्यं तत्र न विवक्षितम् अयं तत्र अंशः मनोरमायामस्ति तत्र शब्दरत्ने अत्र उपसंख्यानादाः सम्बुद्धाविति अर्हन्तं पुत्रम् अभिधातुं यो मातृशब्दः अर्हते इति तत्र चतुर्थ्यन्तं विद्यते मातुर्मातच् पुत्रार्थम् अर्हते अर्हते अर्हन्तम् अभिधातुं तत्र क्रियार्थोपपदस्य च कर्मणि स्थानिनः इति चतुर्थी अर्हन्तम् अभिधातुं यो मातृशब्दः प्रयुज्यते तस्य मातृशब्दस्य स्थाने मातजादेशः सापेक्षत्वेपि अत एव निपातनात् समासः तत्र पुत्रार्थम् इत्यत्रापि तत्र समासः पुत्राय इत्येव अर्थः चतुर्थी तदर्थार्थविलिखितसुखरक्षितैः इति सूत्रेण पुत्रशब्दस्य अर्थशब्देन समासे पुत्रार्थम् इति भवति पुत्राय इत्यर्थः तत्र अर्हते पुत्राय इति विवक्षा अर्हन्तं पुत्रम् अभिधातुम् अर्हते पुत्राय अर्हन्तं पुत्रम् अभिधातुं यदा मातृशब्दः उपादीयते तस्य मातृशब्दस्य स्थाने मातजादेशः तत्र अर्हते पुत्राय इति प्रयोक्तव्ये अर्हते पुत्रार्थम् इति प्रयोगः वार्तिककृता कृतः तत्र अर्हते इति सति विशेषणे पुत्राय इत्यर्थे अर्थशब्देन कथं समासः इति प्रश्ने तत्र सापेक्षत्वेपि अस्मादेव निपातनात् समासः वार्तिककृता अयं प्रयोगः कृतः इति कृत्वा दोषो नास्ति अर्हत्वञ्च पुत्रस्य मातृद्वारकमेव तदाह मात्रा पुत्रस्य श्लाघ्यत्वे द्योत्ये तत्र अर्हते इत्यस्ति खलु अर्हते पुत्राय इति स्थिते अर्हाय इत्यत्र इति विग्रहे पुत्राय इत्यत्र पुत्राय इति विग्रहे पुत्र चतुर्थ्यन्तस्य पुत्रशब्दस्य अर्थशब्देन समासः अर्थेन नित्यसमासः विशेष्यनिघ्नता च इत्यस्ति खलु तस्मात् तत्र चतुर्थ्यन्तस्य पुत्राय इत्यस्य अर्थशब्देन समासः पुत्रार्थम् इति भवति परन्तु यदा पुत्राय इति चतुर्थ्यन्तस्य अर्हते इति विशेषणापेक्षा भवति सविशेषणत्वात् सापेक्षत्वात् सामर्थ्यं नास्ति तथा च पुत्राय पुत्राङ्गे अर्थासु तावतः कथं समासः कर्तुं शक्यते न शक्यते वस्तुतः एवं विशेषणापेक्षा वर्तते सविशेषणानां वृत्तिर्न इत्यस्ति खलु तथापि तत्र वार्तिककृतः समासः कृतः सः कथम् इति प्रश्नः तत्र उच्यते निपातनात् समासः इत्युक्ते वार्तिककृतः समासः कृतः इत्येव तथा निपातनं कृतम् इत्युक्ते अस्माभिरपि प्रयोगः कर्तुं शक्यते इति न सः वार्तिककृत् प्रयुक्तः प्रयोगः वार्तिककृत् प्रयुक्तत्वात् साधुरेव इत्येव परन्तु तत्र ईदृशप्रयोगः तत्र शास्त्रे दृश्यते मातुर्मातच्च पुत्रार्थम् इति
न केवलस्य पुत्रस्य कृते केवलाय केवलं पुत्रम् अभिधातुं मातजादेशो न कर्तव्यः, किन्तु पुत्रस्य अर्हत्वमपि अपेक्षितम् इति कृत्वा अर्हते इति योजितं। प्रागेव समासः कृतः, कृतात् समासात् तत्र निवृत्तिर्नास्ति इति कृत्वा अर्हते इति योजितम्। न लोभः सुप्सरसंज्ञातुग्विधिषु इत्युक्त्वा सूत्रकृतात् झटिति चिन्तितं तत्र कृति तत्र सुप्स्वरसंज्ञा तुग्विधिषु तुग्विधिः इत्युक्ते कृत्प्रत्ययनिमित्तः यः तुक् इति आलोचितम्। अन्योपि तुग् अस्ति, सर्वत्र तुग्विधौ न भवति इति कृत्वा कृति इति योजितं। पश्चात् तद् आलोचितं, पश्चात् योजितम्। एवम् अन्यत्रापि वर्तते, बहुत्र वर्तते, मया एतत् परिशीलितं। यद् आलोचितं तत् यत् पुरस्तात् स्फुरितं तत् पठ्यते, पश्चात् परिष्कारो विधीयते। न चेत् एतदस्ति खलु भाष्ये वर्तते, पुरस्तादिदम् आचार्येण दृष्टं तत् पठितं, पश्चादिदम् इदमपि दृष्टं तदपि पठितं, न चेदानीम् आचार्याः सूत्राणि कृत्वा निवर्तयन्ति। यत् स्फुरितं तत् पठ्यते। एवम् अर्हत्वञ्च तत्र अर्हते इत्यत्र अर्हन् अर्हधातोः शत्रुप्रत्ययः अर्हः प्रशंसायामिति तत् अयं शत्रुप्रत्ययः प्रशंसामपि द्योतयति। तस्मात् तत्र अर्हत्वम् इत्युक्ते प्राशस्त्यं प्रशंसनीयत्वम् इत्यर्थः। अर्हत्वञ्च पुत्रस्य श्लाघ्यत्वं पुत्रस्य मातृद्वारकमेव तदाह मात्रा पुत्रस्य श्लाघ्यत्वे द्योत्ये इति। अपवादः इति अयं नद्यर्तश्च इति विहितस्य कपः अपवादः अयं समासान्तः मातच् कथम् इति चेत् तत्र सम्बुद्धौ परे मातजादेशो भवति। समासकाले एव समासान्तः कप्, तथा च यदा कपः प्रसङ्गः तदानीं सम्बुद्धिर्नोत्पन्नः, तर्हि पश्चात् सम्बुद्धेः प्रसङ्गः, इदानीमेव कप् प्राप्तः। एवञ्च उपसञ्जनिष्यमाणा सम्बुद्धिः उपसञ्जातं कपं बाधते। एवमपि भवति इति उत्सर्गापवादभावः तादृशस्य युगपत् तत्र द्वयोः प्रसङ्गे एव उत्सर्गापवादभावः इति नास्ति। इदानीम् उत्सर्गस्य प्रसङ्गः, पश्चादपवादः भविष्यति इति कृत्वा पश्चात् जनिष्यमाणोऽपि मातच् सञ्जातमपि कपं बाधते। तदेव उच्यते यदि इदं न स्यात् तदा प्राप्नोति इति भावः। यदि इदं न स्यात् इत्युक्ते इदं वचनं यदि न स्यात्, मातुर्मातच्च पुत्रार्थमर्हते इति वचनं यदि न स्यात्, तर्हि अवश्यं सम्बुद्धावपि हे मातृका गार्गी मातृका इति कबेव भवति इति अभिप्रायः। इदानीम् इतोपि बहु अग्रे गतं। आवन्तम् अङ्गम् इति कुत्र अम्बार्थनद्योर्ह्रस्वः अनन्तरं तत्र कौमुद्यां
यद्यपि जरसादेशस्य जराया जरसन्नितरस्यामित्यस्य स्थानिवद्भावेन आबन्धतामाश्रित्य औङ आपः आङिचापः याडापः नाम जराया जरसन्नितरस्यामिति जरसादेशे कृते स्थानिवद्भावेन आबन्धत्वम् आश्रित्य औङ आपः आङिचापः याडापः ह्रस्वनद्यापः ङेरां नद्यां नीभ्यः इति च पञ्चापि विधयः प्राप्ताः। एवं निस् निश् पृत्सु नस् निश् पृत्सु तथापि अनल्विधा इत्युक्तेर्न भवन्ति इत्यस्ति। कथम् अनल्विधाविति स्थानिवद्भावप्रतिषेधः इति चेत् अल्विधित्वार्थम् आ आप इति प्रश्लिष्य आगाररूपस्यैव आपः सर्वत्र ग्रहणात् सर्वत्र आ आप इति आगारप्रश्लेषः क्रियते। तथा च आगाररूपः यः आप इत्येवम् अल्विधित्वं सम्पाद्य स्थानिवद्भावप्रतिषेधः क्रियते। एवं हल्ङ्याप् सूत्रेऽपि आ आप ङि इ इति प्रश्लेषात् अतिघट्वः निष्कौशाम्बिः इत्यादि सिद्धेः दीर्घग्रहणं प्रत्याख्येयम् इत्यस्ति। अनन्तरं न च एवमपि अतिखट्वाय इत्यत्र खट्वाम् अतिक्रान्तः इत्यर्थे अतिखट्वः तत्र अतिखट्व ङे इत्यवस्थायां ङेर्यः सुबिच इति दीर्घे अतिखट्वा य इत्यस्ति। अत्रापि आकारो विद्यते। तत्र स्वाश्रयम् आकारत्वं स्थानिवद्भावेन आप्त्वं च पूर्वं तत्र खट्वामतिक्रान्त इति विगृह्य अति खट्वा अमु इति कृतं सुब्लुक् तत्र गोस्त्रियोरुपसर्जनस्य इति ह्रस्वकृतः आपस्थाने अकारः कृतः तस्य अकारस्य इदानीं सुबिज इति दीर्घकृतः अयम् आकारकृतः आपस्थाने अकारः अकारस्य स्थाने आकारः अस्मिन् आकारे स्वाश्रयम् आकारत्वमस्ति स्थानिवद्भावेन आप्तुमपि अस्ति एवञ्च आकाररूपः यः आप् इति अत्र वक्तुं शक्यते। तथा च याडापः इति आबन्ध तत्र याडापः इति सूत्रेण याडागमः ङे प्रत्ययस्य कथं न भवति इति प्रश्ने दीक्षितस्य एकम् उत्तरं प्राचीनानाम् अन्यदुत्तरं तत्र स्वकीयम् उत्तरं किम् आबन्तं यदङ्गं याडापः इत्यत्र आबन्धादङ्गात् परस्य ङेः याडागमः आबन्तं यदङ्गं ततः परस्य याड्विधानम् इति दीक्षितस्य समाधानम्। इदानीं तर्हि आबन्तं यदङ्गम् इत्यत्र किमर्थं तथा तादृशं समाधानं किमर्थम् इति चेत् अन्यथा यत्तु तत्र यत्तु याडापः इति सूत्रं व्याचक्षाणैः उक्तम् अतिखट्वाय इत्यत्र लाक्षणिकत्वात् न याट् अतिखट्वाय इत्यत्र स्वाश्रयम् आकारं तत्र स्थानिवद्भावेन आप्त्वं च आश्रित्य याडापः प्राप्नोति इति तैरपि ज्ञातं। तत्र समाधानं तैरुच्यते अतिघट्वाय इत्यत्र लाक्षणिकत्वात् न याट् अयम् अतिघट्वा ङे इति स्थिते सुबिजेति सूत्रेण कृतः आकारः लाक्षणिकः अतः लक्षणप्रतिपदोक्तयोः इति तत्र समाधानं भवति इति तत्र समाधानम् उक्तं प्राचीनैः। एवम् अतिसर्वाय इत्यत्र सर्वान् अतिक्रान्ता न सर्वाः अतिक्रान्तः सर्वाः अतिक्रान्तः सर्वाम् अतिक्रान्तः
इत्यर्थे अतिसर्वशब्दः। तस्मात् चतुर्थ्यां तत्रापि अतिसर्वा इति आकारे जाते, तत्रापि स्थानोद्भावेन आबन्धत्वम् आश्रित्य सर्वनाम्नः स्याट् प्राप्नोति। उभयत्रापि लक्षणप्रतिपदोक्तपरिभाषया समाधानमुक्तं। तद्रभसात् नाम अनालोच्य तदुक्तम्। न हि कुतः न ह्यतिदेशविषये लक्षणप्रतिपदोक्तपरिभाषा प्रवर्तते। तत्र स्थानीयोद्भावेन आप्त्वम् अतिदिश्यते। अतिदेशविषये लक्षणप्रतिपदोक्तपरिभाषा न प्रवर्तते। कुतः? अतिदेशवैयर्थ्यापत्तेः। अनापि तत्र आप्त्वम् अतिदिश्यते खलु। आप्त्वे अतिदिष्टे इदं लाक्षणिकम् इति भवता उच्यते। तर्हि तत्र अतिदेशस्यैव फलं तत्र किम्? अतिदेशेन आप्तुमानीय इदानीं तत्र अतिदिष्ट आप्त्वकः अयं शब्दः लाक्षणिकः इत्युक्त्वा लक्षणप्रतिपदोक्तपरिभाषा प्रवर्तते चेत् प्रतिपदोक्तस्य यो विधिः सः अत्रापि भवतु इति कृत्वा अतिदेशकृतः। तर्हि तत्र लक्षणप्रतिपदोक्तपरिभाषया तत्र प्रतिपदोक्तस्य आपः विधिः अत्र न भवति इत्युच्यते। तर्हि अतिदेशः एव किमर्थं कृतः इति। तस्मात् अतिदेशविषये अतिदेशेन यत्र लाक्षणिकत्वं तादृशस्थले लक्षणप्रतिपदोक्तपरिभाषा न सञ्चारणीया। तेन याट् दुर्वारः। अतः अतिखट्वाय इत्यत्र तद्रीत्या तत्र याट् प्राप्नोत्येव। तत्र समाधानम् आबन्तं यदङ्गम् इति अस्मदुक्तरीत्यैव वक्तव्यम्। तदानीम् अतिघट्वा ङे इत्यवस्थायां कथं तत्र वारणं भवति? आबन्तं यदङ्गम् इति उच्यते चेत् आबन्तं यदङ्गं ततः परस्य ङे प्रत्ययस्य ङितः याडागमो विधीयते। इदानीम् आबन्धत्वं कस्य? आबन्धत्वं नाम यस्मात् प्रत्ययविधिः तदादिप्रत्ययङ्गम्। अतिखट्वा इत्यत्र खट्वा मात्रे अङ्गत्वं नास्ति। अतिघट्वा इति तावति समुदाये आबन्धत्वमस्ति। आबन्धत्वम् आनेतुं शक्यते। अवगतं वा? कथं? तत्र स्त्रीप्रत्यये च अनुपसर्जने न इति निषेधो वर्तते। यस्मात् प्रत्ययविधिः प्रत्ययग्रहणे यस्मात् स विहितः तदादेः तदन्तस्य ग्रहणम् इति परिभाषा विद्यते। तया परिभाषया तु खट्वा इति एतावानेव समुदायः आबन्तो भवति। परन्तु तत्र अनुपसर्जन स्त्रीप्रत्ययविषये तदादिनियमो नास्ति। उपसर्जनस्त्रीप्रत्ययविषये एवं व्यत्यासो जातः। स्त्रीप्रत्ययविषये तदादिनियमः अस्ति। तथा च इदानीं खट्वा इति एतावानेव समुदायः आबन्तो भवति। तस्य इदानीम् अङ्गसंज्ञा नास्ति। ङे प्रत्ययं प्रति अङ्गसंज्ञा समुदायं प्रति भवति। आबन्धत्वं तु खट्वा इति तावति समुदाये आबन्धत्वम्, अतिखट्वा इति समुदाये अङ्गसंज्ञा। एवञ्च आबन्धं यदङ्गं ततः परस्य ङे प्रत्ययस्य इत्युक्तिः प्रकृतेन प्रवर्तते। तथा च आबन्तं यदङ्गम् इति व्याख्यानेन अतिघट्वाय अतिसर्वाय इत्यादौ तत्र दोषः वारयितुं शक्यते। लक्षणप्रतिपदोक्तपरिभाषा तु न प्रवर्तते। स्याडस्तु प्रसङ्ग एव नास्ति। अतिसर्वाय इत्यत्र तु
सर्वशब्दः उपसर्जनं भवति इति कृत्वा संज्ञोपसर्जनप्रतिषेधात् सर्वनामसंज्ञा एव नास्ति। तस्मात् तत्र स्याडः प्राप्तिरेव नास्ति। अतिसर्वाय इत्यत्र सर्वाम् अतिक्रान्तः अतिसर्वः, तत्र तु सर्वशब्दः उपसर्जनं भवति। उपसर्जनस्य सर्वादेः सर्वनामसंज्ञा प्रतिषिध्यते। तस्मात् अतिसर्वाय इत्यत्र स्याड् आपादनमेव अयुक्तम्। अतिघट्वाय इत्यत्र याडापादनं युक्तं, समाधानं भवदुक्तं तु न युज्यते। तस्मात् मदुक्तमेव समाधानं ग्राह्यम्। तत्र शब्दरत्नकारः किं वदति? वैयर्थ्यापत्तेरिति लक्षणप्रतिपदोक्त अतिदेशविषये तत्र लक्षणप्रतिपदोक्तपरिभाषायाः सञ्चारे सति अतिदेशस्यैव वैयर्थ्यापत्तिः इति यदुक्तं तत्र ननु आकारोऽयं लाक्षणिक इति तदाशयः। आकारोऽयं लाक्षणिकः इति तदाशयः। कस्य आशयः? अतिखट्वाय इत्यत्र स्वाश्रयम् आकारं तत्र स्थानोद्भावेन तत्र आप्तुञ्च आनीय अथवा आप्तुस्यापि सम्भवात् याडाबा इति इत्यस्य याड् प्राप्तिरस्ति। अतः लक्षणप्रतिपदोक्तपरिभाषया तत्र समाधानं ये वदन्ति तेषां कः आशयः? अयम् आकारः लाक्षणिकः, अयम् आप् लाक्षणिकः इति नोच्यते, किन्तु आकारो लाक्षणिकः इति। आकारस्य लाक्षणिकत्वं तु युज्यते। न च खट्वाय इत्यत्रापि याड् अनापत्तिः। यदि आकारः लाक्षणिकः इत्युच्यते खट्वाय इत्यत्र खट्वायै इत्यत्रापि न च खट्वायै इत्यत्रापि याड् अनापत्तिः। कुतः? खट्वशब्दात् टाप् अजादितस्टाप्। खट्वा इति अकारस्य टाब् आकारस्य च अगस्सवर्णे दीर्घे इति सवर्णदीर्घे योऽयम् आकारो निष्पन्नः स खट्वा इत्यत्र श्रूयते। सोऽपि आकारो लाक्षणिकः एवं तर्हि तथा च लाक्षणिकस्थले याडापः न भवति इति किल इदानीं वक्तव्यं। तदानीं खट्वाय इत्यत्रापि इष्टोपि याट् न सिद्ध्यति इति वक्तुं न शक्यते। कुतः? तथा सति याडापः इति सूत्रस्यैव वैयर्थ्यं स्यात्। यत्र यत्र आप् भवति अजाद्यतष्टापि अदन्तादेव टाप् भवति सर्वत्र प्रायः। तर्हि अदन्तादेव टाप् भवति चेत् सर्वत्र सवर्णदीर्घसूत्रेणैव आकारो निष्पद्यते। स च लाक्षणिकश्चेत् याडाप इति सूत्रमेव व्यर्थं खलु इति चेत् तद् व्यर्थं नास्ति। तस्य सूत्रस्य तु हलन्ताद् यत्र टाप् भवति वष्टिभागुरिरल्लोमम् अवाप्योरित्यस्ति खलु। तथा च वाचा निशा उष्णिः इत्यादि स्थले तत्र निश् टाप् इत्यस्ति। तत्र तु निशा इति सिद्धे अयम् आप् प्रतिपदोक्त एव आप्। तस्मात् तत्र याड् विधानं चरितार्थम् इति वक्तुं शक्यते। न च खट्वाय इत्यत्रापि याड् अनापत्तिः सूत्रं तु निशाय इत्यत्र चरितार्थम् इति न च वाच्यम्। तस्मात् अयम् आकारः अतिखट्वा ङे इत्यवस्थायां यः आकारः श्रूयते सः आकारः लाक्षणिकः। खट्वा इत्यत्रापि आकारो लाक्षणिकः। तथापि तत्र एवञ्च तथापि तत्र याट् सिद्ध्यति। तर्हि खट्वायै इत्यत्र खट्वायै इति न सिद्ध्यति। निशायै इत्यत्र चरितार्थः याट्
लाक्षणिके खट्वा ङे इत्यत्र कथं प्रवर्तते इति प्रश्नस्य उत्तरं वक्तव्यं खलु। तत्र किम् उत्तरं, यस्य रूपस्य लक्षणप्रवृत्तिं विना न सम्भवः, यस्य रूपस्य लक्षणप्रवृत्तिं विना न सम्भवः तस्यैव लाक्षणिकस्य परिभाषाविषयत्वात् न च इह तथा। एकादेशतः प्रागपि तद्रूपसम्भवः तद्रूपसत्त्वादिति इति। इत्युक्ते खट्वायै इत्यत्र एकादेश अनन्तरं खलु आकारो लाक्षणिकः इति भवता उच्यते। खट्वा टाप् ङे इत्यवस्थायां तत्र आप् वर्तते। यस्य तु आकारस्य अतिघट्वा इत्यत्र तु अतिघट्वा ङे इति स्थिते सुविजेति दीर्घे कृते यः आकारः सः तत्र लक्षणं विना न निष्पाद्यते। खट्वायै इत्यत्र आप् तु प्रतिपदोक्तः आप् विद्यते। आपः स्वरूपं तु लक्षणं निष्पन्नं। यद्यपि आपासः एकादेशे सति अन्यः आकारो भवति सः लाक्षणिको भवतु नाम, परन्तु आपः स्वरूपं स्वतः सिद्धं प्रतिपदोक्तमेव। परन्तु अतिघट्वा ङे इत्यत्र तु यः आकारः सः लाक्षणिक एव। तस्मात् अतिघट्वा ङे इत्यत्र लक्षणप्रतिपदोक्तपरिभाषा व्यापारयितुं शक्यते। खट्वायै इत्यत्र तस्या परिभाषायाः अतिप्रवृत्तिश्च न भवति। एवं तत्र ये व्याचक्षाणाः अतिघट्वायै इत्यत्र याड आपत्तिं लक्षणप्रतिपदोक्तपरिभाषया परिहरन्ति तेषाम् आशयमेवं वक्तुं शक्यते खलु इति ननु ननु इति चेन्न इति तावतः भागस्य अयमर्थः। तत्र प्रौढमनोरमाकारेण किमुक्तम्, अतिघट्वायै इत्यत्र याड् वारणं लक्षणप्रतिपदोक्तपरिभाषया यत् पूर्वैः कृतं तद् अयुक्तम् इत्युच्यते। कुतः, अतिदेशस्थले नाम आप्तुम् अतिदिश्य अतिदिष्टः अयम् आप् लाक्षणिकः, अतः अतिदेशे लक्षणप्रतिपदोक्तपरिभाषायाः सञ्चारः अयुक्तः इति दीक्षिताशयः। शब्दरत्नकारः कथयति, अत्र अतिदिष्टे आपि अतिदिष्टम् आपमादाय लक्षणप्रतिपदोक्तपरिभाषा न सञ्चार्यते, किन्तु योऽयम् आकारः अस्ति यत्र आप्तुम् अतिदिष्टं सः आकारः लाक्षणिकः खलु। तथा च लाक्षणिके आकारे लाक्षणिकम् आकारमादाय सूत्रस्य प्रवृत्तिर्न कर्तव्या इति तदाशयः वर्णयितुं शक्यते। तथा च दीक्षितस्य आक्षेपो अयुक्तः इत्यागतः। कुत्र याडापसूत्रे आबन्धत्वम् अपेक्षितं खलु। दीक्षस्य अपेक्षा मा भूत्, परन्तु आकारः वर्तते खलु। अस्ति, दीर्घस्य अपेक्षा अस्ति खलु। याडापः सर्वत्र आकाररूपः यः अप् इति व्याख्या कृता खलु। जरसादेशे कृते स्थानिवद्भावेन आबन्धत्वम् आनीय तत्र याडापः आशङ्कितः। तदर्थ एवं जरस् ङे इत्यवस्थायां जरसादेशे आबन्धत्वं स्थानिवद्भावेन एवं सर्वत्रापि तत्र आकाररूपः यः आप् इति व्याख्या कृता। तथा व्याख्या क्रियते चेत् को दोषः? अधिघट्वा या इत्यत्रापि तस्य सूत्रस्य प्रवृत्तिः आशङ्कितुं शक्यते। तत्र समाधानम् आबन्धं यदङ्गम् इति व्याख्यानं। पूर्वैस्तु किं कृतं? लक्षणप्रतिपदोक्तपरिभाषया तत्र दोषो वारितः। तद् लक्षणप्रतिपदोक्तपरिभाषया दोषवारणम् अयुक्तं
इति दीक्षिताभिप्रायः। कस्मात् यत्र युष्माभिः तत्र याडागमः आशङ्कितः तत्र अतिदेशेन तत्र आप्तुमानीयते। एवञ्च अतिदिष्टाप्त्वः अयम् आप् लाक्षणिकः आप्। लाक्षणिके आपि याडापः इति सूत्रं न प्रवर्तते इत्युक्तम्। परन्तु शब्दरत्नकारः कथयति आपः लाक्षणिकत्वं तु अयुक्तं, परन्तु आकारस्य लाक्षणिकत्वं तु वर्तते खलु। अतः पूर्वैः लक्षणप्रतिपदोक्तपरिभाषया यद् वारणं कृतं तत् आपम् अतिदिश्य तत्र इति न, किन्तु लाक्षणिकम् आकारमादाय तत्र याडापः इति सूत्रं न प्रवर्तनीयम् इति तदाशयः वर्णयितुं शक्यते। गतं वा? तथा च दीक्षितस्य आक्षेपः अयुक्तः इत्यागतम्। तत्र स्वयमेव इति चेत् न, दीक्षितस्य आक्षेपः युक्त एव। कथं युक्तः? अयं दीक्षितस्य आशयः वर्णग्रहणे तद् अप्रवृत्तेः तैरप्युक्तत्वेन वर्णग्रहणे लक्षणप्रतिपदोक्तपरिभाषा न प्रवर्तते इति वर्तते कश्चित् पक्षः। वर्णग्रहणे लक्षणप्रतिपदोक्तपरिभाषा न सञ्चारणीया इति कश्चित् पक्षो वर्तते। स पक्षः तेषां तत्र एवं तत्र व्याचक्षणानामपि सम्मतम्। तैरपि वर्णग्रहणे लक्षणप्रतिपदोक्तपरिभाषा न सञ्चार्यते। तथा च तैः वर्णग्रहणे लक्षणप्रतिपदोक्तपरिभाषा न प्रवर्तते इति यैरभ्युपगतं ते एव इदानीं लाक्षणिके आकारे लक्षणप्रतिपदोक्तपरिभाषा न सञ्चारणीया इति वदन्ति। एतन्मनसि निधाय दीक्षितैः आक्षेपः कृतः इति। स आक्षेपः, दीक्षितोक्तः आक्षेपः युज्यते। तदेव वर्णग्रहणे तदप्रवृत्तेः उक्तत्वेन स्वसम्मत अथवा स्वाभ्युपगमविरोधः, स्वाभ्युपगमविरोधादित्यभिमानः। तान् प्रति युज्यते। वस्तुतः आक्षेपः अयुक्तः, परन्तु तान् प्रति युक्तः। यैः एवं तत्र व्याख्यानं कृतं तान् प्रति अयम् आक्षेपो युक्तः, न तु अन्यान् प्रति। एवञ्च कथञ्चित् तत्र आक्षेपः तत्र योजयितुं शक्यते इत्यभिमानः। तत्रापि कः अभिमानः इत्युक्ते एवम् अभिमन्यते दीक्षितः। कुतः एवम् उच्यते इति चेत् तत्र अरुचिबीजं किञ्चिदस्ति। किं तत्? वर्णग्रहणे लक्षणप्रतिपदोक्तपरिभाषायाः सञ्चारः अस्ति एव। वर्णग्रहणे लक्षणप्रतिपदोक्तपरिभाषा न सञ्चारणीया इति यदस्ति, यदभ्युपगतं तैः तदयुक्तम्। कुतः? तत्र दादाघ्वदाप् एव खलु। ओत् सूत्रे, प्रगृह्यसंज्ञाविधायके ओत् सूत्रे अधोभवत् इत्यत्र यः ओकारः तत्रापि न वर्णविषये वर्णग्रहणेपि सा परिभाषा भाष्यकृते एव सञ्चारिता। तस्मात् वर्णग्रहणे तस्याः परिभाषायाः सञ्चारः तत्र सिद्धान्तसम्मतः। अतः तद्विरुद्धं पक्षमादाय तैः यत् तत्र समाधानमुक्तं न यत् समाधानमुक्तं
समाधानम् उक्तवतां तेषां कः अभ्युपगमः वर्णग्रहणे तत्र लक्षणप्रतिपदोक्तपरिभाषा न प्रवर्तते इति अभ्युपगमः तेषां। याडाप इति सूत्रं ये व्याचक्षते पूर्विकाः तैः वर्णग्रहणे लक्षणप्रतिपदोक्तपरिभाषा न सञ्चारणीया इति अभ्युपगमः कृतः। तैरेव इदानीं वर्णग्रहणे लक्षणप्रतिपदोक्तपरिभाषया समाधानम् उक्तम्। तस्मात् तान् प्रति दीक्षितस्य आक्षेपो युक्तः, वस्तुतः अयुक्तः इति दर्श्यते। अनन्तरं किमस्ति? अभवत् खलु तत्र तत् सूत्रं समाप्तं। नीतिह्रस्वश्च तत्र किञ्चित् एवमेव सिद्धान्ते लक्षणप्रतिपदोक्तपरिभाषा वर्णग्रहणेऽपि तत्र भाष्येऽपि सञ्चारिता इयं परिभाषा। तस्मात् वर्णग्रहणे इयं परिभाषा न प्रवर्तते इति अन्यत्र यत् तैः आश्रितं तद् अयुक्तम्। शक्यते। अतिघट्वाय इत्यत्र अयम् आकारो लाक्षणिकः, अतः लक्षणप्रतिपदोक्तपरिभाषया तत्र समाधानं वक्तुं शक्यते सिद्धान्ते। शब्दरत्नकारपक्षे खट्वाय इत्यत्र तु आकारो लाक्षणिको न, तत्र तु आप् वर्तते, तद् उक्तं। यत्र यद्यपि खट्वा इत्यत्र अकसवर्णे दीर्घ इत्यनेन आकारो लभ्यते, अकारस्य आभासः एकादेशे निष्पन्नः आकारः लाक्षणिकः, तथापि सवर्णदीर्घात् पूर्वं तत्र यः आप् वर्तते स तु प्रतिपदोक्त एव, परन्तु अधिघट्वाय इत्यत्र यः आकारः सः लक्षणनिष्पन्न एव। तादृशस्थले लक्षणप्रतिपदोक्तपरिभाषा स्मारयितुं शक्यते। कुत्र पूर्वान्तरोद्भावेन कः खट् अतिघट्वा इत्यत्र आकारे एव अस्ति खलु। न तत्र सुबिज इति सूत्रेण ह्रस्वस्य अकारस्य स्थाने अयम् आकारो जातः। खट्वाय इत्यत्र तु यः आकारः सः आभासः एकादेशेन निष्पन्नः। यद्यपि आभासः एकादेशेन निष्पन्नः एकया दृष्ट्या लाक्षणिकः, तथापि आप् तत्र वर्तते, सः लाक्षणिको न। इत्युक्ते परादि उद्भावेन तत्र आप् वर्तते। तम अपमादाय याट् कर्तुं शक्यते। अतिघट् याट् वारयितुं शक्यते। अतिघट्वाय इत्यत्र याट् प्राप्तः स्थाने उद्भावेन आप्तुम् अनीयते। एवं इदानीं खट्वा टाप् तयोरेकादेशः आकारः, तत्र गोस्त्रियोरुपसर्जनस्य इति ह्रस्वः आकारः, ह्रस्वस्य आकारस्य स्थाने आकारः। इदानीं परादि उद्भावेन आप्तुं
तदाप्तुं स्थानिवद्भावेन ह्रस्वे तदेव आगारे स्थानिवद्भावेन आनेतुं शक्यते स्वतः आगारत्वमपि अस्ति एवञ्च स्वतः आगारः स्थानिवद्भावेन आप्तुम् एतदादाय याट् तत्र अपाद्यते लक्षणप्रतिपदोक्तपरिभाषया समाधानम् उक्तम् दीक्षितः किं चिन्तितवान् तत्र लक्षणप्रतिपदोक्तपरिभाषया अयम् आप् इदानीं कतिघट्वा ङे इत्यत्र यः आकारः श्रूयते सः लाक्षणिकः आप् इति मन्यते शब्दरत्नकारः किं मन्यते अयं लाक्षणिकः आकारः इति लाक्षणिकः आप् इति तु वक्तुं न शक्यते कुतः अथवा लाक्षणिकत्वेपि तत्र प्रवर्तते कुतः अतिदेशविषये लक्षणप्रतिपदोक्तपरिभाषायाः असञ्चारे अतिदेश एव व्यर्थः तस्मात् अतिदिष्टेपि आपि लक्षणप्रतिपदोक्तपरिभाषा सञ्चारयितुं शक्यते आकारः यः अस्ति लाक्षणिकः तत्र वर्णग्रहणे लक्षणप्रतिपदोक्तपरिभाषायाः सञ्चारः न कर्तव्यः इति यैः स्वीक्रियते तैरेव इदानीं तैरेव लक्षणप्रतिपदोक्तपरिभाषा आश्रीयते तत्र प्रक्रियाकौमुदी विद्यते प्रक्रियाकौमुद्याः प्रसादः इति व्याख्या तस्य प्रकाश इति व्याख्या तत्र तेषां खण्डने एव प्रबुढमनोरमाकारः प्रवर्तते तस्मात् प्रक्रियाकौमुद्यामेव वा तद्व्याख्यायां प्रसादे वा तद्व्याख्यायां प्रकाशे वा एते विषयाः वर्तन्ते तैः किं कृतं लक्षणप्रतिपदोक्तपरिभाषा वर्णग्रहणेन प्रवर्तते इति अन्यत्र आश्रितं तैरेव इदानीं लाक्षणिके आकारे तत्र लक्षणप्रतिपदोक्तपरिभाषा सञ्चारेण याड्वारितः तदेतदयुक्तं दीक्षितस्य को दोषः लाक्षणिकम् आपमादाय लक्षणप्रतिपदोक्तपरिभाषा आश्रित्य तत्र नाम याडागमवारणमयुक्तं कुतः लाक्षणिकेपि आपि प्रवर्तते एव सूत्रं लक्षणप्रतिपदोक्तपरिभाषया तत्र अतिदिष्टम् आपं लाक्षणिकं स्वीकृत्य वारणमयुक्तं कुतः अतिदेशवैयर्थ्यापत्तेः तस्मात् तत्र अतिदिष्टः आप् लाक्षणिकः आकारः लाक्षणिकः तत्र आकारो लाक्षणिकः इत्यंशमादाय लक्षणप्रतिपदोक्तपरिभाषया समाधानं युज्यते अतिदिष्टः आप् लाक्षणिकः आप् इति कृत्वा लक्षणप्रतिपदोक्तपरिभाषया तत्र वारणम् अयुक्तम् इति दीक्षितस्य आशयः तर्हि स विषयः अवसितः इदानीं नीतिह्रस्वश्च इति सूत्रम् नीतिह्रस्वश्च अप्राप्तविभाषेयं कथं ह्रस्वयोः अप्राप्तौ इतरयोस्तु नेयङ्गुवंस्थानौ इति निषेधे प्राप्ते आरम्भात् तत्र नीतिह्रस्वश्च चकारेण यु इति आनीयते ईकारस्य ऊकारस्य च तत्सम्बन्धिनः ह्रस्वस्य च नीतिपरे नदीसंज्ञा विधीयते विकल्पेन वामि इति सूत्रात् वा इति अनुवर्तते एवञ्च अनेन सूत्रेण नदीसंज्ञा विकल्पः क्रियते स च विकल्पः अप्राप्ते विभाष कथम् अप्राप्तिः इति चेत् ह्रस्वस्य नदीसंज्ञैव न कृता दीर्घस्य ईकारस्य उकारस्य च नित्यस्त्रीलिङ्गस्य इयङुवङ्स्थानस्य
नेयङ् इति तत्र निषेधः कृतः। एवञ्च इयङ् स्थानयोः दीर्घयोः इवर्णयोः नदीसंज्ञा प्रतिषिद्धा। सा प्रतिषिद्धा संज्ञा सर्वासु विभक्तिषु तत्र संज्ञां प्रतिषेधति। एवम् अप्राप्तायां नदीसंज्ञायां तत्र आरभ्यते इति कृत्वा अप्राप्ते विभाषा। सर्वत्र अप्राप्ता अथवा प्रतिषिद्धा संज्ञा ङिति विधीयते। ह्रस्वस्य विषये ङिति विधीयते। इह इयङ् स्थानौ अथवा तत्र एतत् पश्यामः शब्दरत्नं तावतः अंशस्य शब्दरत्नं पश्यामः। ह्रस्वयोरप्राप्ता विधि अत एव यूस्त्र्याख्यौ इति सूत्रे ह्रस्वघटितवाक्ये न इति निवृत्तम् इत्युक्तं भाष्ये। तत्र ह्रस्वयोः तत्र यूस्त्र्याख्यो नदी इत्यत्र यू इति निर्देशः द्वन्द्वो वा दीर्घयोः तत्र द्वन्द्वो वा इति तत्र विचारः कृतः। यदि दीर्घयोः तदानीं युवौ इति स्यात् इति निर्देशः कर्तव्यः। ह्रस्वयोश्चेत् यू इति निर्देशो युक्तः। तथा च तत्र तथा विचारः कृतः। तस्मात् ह्रस्वयोः अप्राप्तौ यदि यू इति ह्रस्वयोः निर्देशः तर्हि कथम् अप्राप्तावित्युच्यते इति शङ्का स्यात्। तत्र उच्यते यूस्त्र्याख्यौ इति सूत्रे ह्रस्वघटितवाक्ये तत्र नितिह्रस्वश्च इत्यत्र यूस्त्र्याख्यौ इत्यनुवर्तते न इत्यनुवर्तते। नितिह्रस्वश्च इत्यत्र यू इत्यनुवर्तते, स्त्र्याख्यौ इत्यनुवर्तते, नदी इत्यनुवर्तते, न इयङ् वङ् स्थानौ अस्त्रि इत्यपि अनुवर्तते, वा इत्यपि अनुवर्तते। एवं सर्वम् अनुवर्त्य वाक्यद्वयं क्रियते। ह्रस्वविषयकम् एकं वाक्यं, दीर्घविषयकम् अन्यद्वाक्यं। तत्र दीर्घविषयकवाक्ये न इति सम्बध्यते, ह्रस्वविषयकवाक्ये न इति न सम्बध्यते इति भाष्यकृता दर्शितम्। तदानीं कः संशयः तत्र तर्हि उभयत्र विभाषा इति वक्तव्यं। सः विचारः भवतु नाम तिष्ठतु। इदानीं ह्रस्वयोः इवर्णोवर्णयोः ङिति नदीसंज्ञा विकल्पः कर्तव्यः। दीर्घयोरपि तत्र नदीसंज्ञा विकल्पः कर्तव्यः। दीर्घयोः यूस्त्र्याख्यो नदी इति सूत्रेण प्राप्ता संज्ञा प्रतिषिध्यते। नेयङ् स्थानौ इति सूत्रेण यो निषेधः कृतः तत्र इदानीं सङ्कोचः क्रियते। ङिदतिरिक्तविषयकतया तत्र तस्य वाक्यस्य सङ्कोचः। ङिदतिरिक्तविषयतया नेयङ् स्थानम् इति सूत्रस्य प्रवृत्तिश्चेत् किं भवति? नेयङ् न शब्देन प्राप्तस्य प्रतिषेधः, प्राप्तस्य पक्षे प्रतिषेधः। दीर्घविषये ङितिह्रस्वश्च इति सूत्रे दीर्घविषयकम् एकं वाक्यं, ह्रस्वविषयकम् अन्यद्वाक्यं। दीर्घविषयकेन वाक्येन किं क्रियते? पक्षे निषेधः क्रियते। ह्रस्वविषयकवाक्येन पक्षे विधिः क्रियते। एवं तथा च तस्मिन् पक्षे वाक्यद्वयपक्षे
उभयत्र विभाष इति वक्तुं शक्यते। परन्तु लाघवानुरोधेन दीक्षितास्तु तत्र नेत्यननुवर्त्य तत्र तदेव मया उच्यते यदा वाक्यद्वयम् इति स्वीक्रियते तदानीं दीर्घविषयकवाक्ये न इति सम्बध्यते। यदा नेति सम्बध्यते तदा निषेधः उच्यते। प्राप्तस्य खलु निषेधः। केन प्राप्तः? प्राप्ता संज्ञा इति चेत् यूस्त्र्याख्यो नदी इत्यनेन। तदानीं प्रष्टव्यं सा प्राप्ता संज्ञा नेयङ्गुवङ्स्थानाव् इत्यनेन प्रतिषिद्धा खलु इति। अत्र उच्यते नेयङ्गुवङ्स्थानाव् इति सूत्रं ङिदतिरिक्तविषयं ङितोऽन्यत्र निषेधः। ङिति तु प्राप्ता प्राप्तायाः संज्ञायाः पक्षे निषेधः। ह्रस्वविषये अप्राप्तायाः संज्ञायाः पक्षे विधिः। तथा च उभयत्र विभाषा। परन्तु उभयत्र विभाषायामपि इष्टं सर्वं सिद्ध्यति, अप्राप्तविभाषायामपि इष्टं सिद्ध्यति। अत्र नकारसम्बन्धेन गौरवमस्ति इति कृत्वा वाक्यभेदोऽपि अस्ति इति कृत्वा तत्र लाघवानुरोधेन तत्र अप्राप्त उभयत्रापि दीर्घविषयेपि ह्रस्वविषयेपि अप्राप्तविभाषा इति स्वीकृत्य दीक्षितेन व्याख्या कृता। तत्र इयङ्वङ्स्थानस्य दीर्घिकारान्तस्य निषेधः क्रियते। वाक्यद्वयम् इत्युक्ते ह्रस्वविषयकम् एकं वाक्यं, दीर्घविषयकम् अन्यद् वाक्यं। कथमिति वा? इदानीं यूस्त्र्याख्यो नदी इत्यत्र यू इत्यनेन दीर्घयोरेव खलु ग्रहणं। नेयङ्गुवङ्स्थानावत् अस्त्री इत्यत्रापि वामी इत्यत्रापि ङिति ह्रस्वश्च इत्यत्र ह्रस्वः। इदानीं ह्रस्वस्य विधिः क्रियते। युवोः सम्बन्धी यः ह्रस्वः, दीर्घौ यौ इवर्णो वर्णौ तत्सम्बन्धी यो ह्रस्वः तस्य स्त्रियां विद्यमानस्य ङिति तत्र नदीसंज्ञा पक्षे विधीयते। दीर्घयोः इवर्णोवर्णयोः नित्यस्त्रीलिङ्गयोः इयङुवङ्स्थानयोः ङिति यूस्त्र्याख्यो नदी इति सूत्रेण प्राप्ता संज्ञा प्रतिषिध्यते। नेयङ्गु एतदनुरोधेन नेयङ्गुवङ्स्थानावस्ति इत्यत्र सङ्कोचः क्रियते। स च क्लृप्तत्यागः, अक्लृप्तकल्पना, वाक्यभेदः इति तत्र गौरवमस्ति इति कृत्वा दीक्षितेन किं कृतं? तत्र नेयङ्गुवङ्स्थानावस्त्री इति सूत्रेणैव दीर्घविषये सर्वत्र निषेधः प्राप्तः। तस्मात् निषेधः कृतः। निषेधे कृते अप्राप्ता संज्ञा पक्षे विधीयते इत्याश्रितम्। तस्मात् तत्र अत एव यूस्त्र्याख्यौ इति सूत्रे ह्रस्वघटितवाक्ये न इति निवृत्तम् इत्युक्तं भाष्ये। तत्र अप्राप्तविभाषेयं ह्रस्वयोः अप्राप्तौ इत्यत्र प्रमाणं प्रदर्श्यते नेति निवृत्तम् इति। भाष्यकृतैव तत्र नञ् सम्बन्धः ह्रस्वघटितवाक्ये न कृतः। तस्मात् अवश्यमेव अप्राप्तविभाषा ह्रस्वविषये। निषेधे प्राप्ते
इतरयोस्तु नेयङ्वङ् स्थानौ इति निषेधे प्राप्ते आरम्भात् का पङ्क्तिः अत एव इत्युक्ते ह्रस्वयोः अप्राप्तौ निधिह्रस्वश्च इति इदं सूत्रम् अप्राप्तविभाषा तत्र अस्मिन् सूत्रे अंशद्वयमस्ति ह्रस्वविषयकः एको अंशः दीर्घविषयकः अन्योंशः तत्र ह्रस्वयोः अप्राप्तविभाषा दीर्घयोरपि अप्राप्तविभाषा तत्र ह्रस्वयोरप्राप्तविभाषात्वे किं प्रमाणमिति चेत् भाष्यकृत इव नञः असम्बन्धः कृतः सम्बन्धो न कृतः यूस्त्र्याख्यो नदीति सूत्रे विचार अवसरे निधिह्रस्वश्च इत्यत्र ह्रस्वविषयकवाक्ये न इत्यस्य सम्बन्धो न कृतः इति अतः अप्राप्तविभाषैव ह्रस्वविषयकवाक्ये इति लभ्यते इतरयोस्तु नेयङ् स्थानाविति निषेधे प्राप्ते इति आरम्भादित्यस्ति तत्र भावतात्पर्यगता लाघवानुरोधेन अप्राप्तविभाषात्वमेव उचितमिति भावः इत्युक्ते दीर्घविषयकस्थले तत्र दीर्घयोः विवर्णोवर्णयोः प्राप्तस्य विकल्पेन निषेधः कर्तुं शक्यते तदानीं गौरवमस्ति पक्षे अभावो विधेयो वा पक्षे अभावः कर्तव्यः तदेव भावः विधेयो वा एवञ्च भावविधौ तत्र लाघवमस्ति भावतात्पर्यगता लाघवानुरोधेन अप्राप्तविभाषात्वमेव उचितम् उभयत्र विभाषात्वमपि साध्वेव परन्तु उचिततरमिदम् इति आशयः ह्रस्वयोस्तु तत्र अन्यत्र इह इयङुपङ् स्थानौ स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ इति त्रीणि ईदूतोर्विशेषणानि ह्रस्वयोस्तु स्त्रियामित्येव न तु नित्यस्त्रीत्वपर्यन्तम् स्त्र्याख्यौ इत्यतः स्त्र्याख्यौ इत्यस्य तत्र ह्रस्वविशेषणत्वं तत्र स्त्रीमात्रं तत्र सम्बध्यते स्त्रीत्वमात्रं सम्बध्यते न तु स्त्र्याख्यपदस्य यत् नित्यस्त्रीलिङ्गत्वम् अर्थः तावतः तत्र अर्थस्य विशेषणत्वं नास्ति ह्रस्वयोस्तु स्त्रियामित्येव तत्र मनोरमाकारः स्त्रीशब्दमेव सम्बन्धयति स्त्र्याख्यौ इत्यतः स्त्रीशब्दमात्रमादाय ह्रस्वे तत्र विशेषणं करोति शब्दरत्नकारस्तु स्त्र्याख्यशब्दमेव तत्र आनीय स्त्र्याख्यः यः ह्रस्वः इति तत्र इच्छति उभयोरपि तात्पर्यं समानं तत् कथम् इति तत्र लभ्यते पश्यामः नित्यस्त्रीलिङ्गाविति त्रीणि ईदूतोर्विशेषणानि ह्रस्वयोस्तु स्त्रियामित्येव न तु नित्यस्त्रीत्वपर्यन्तम् अन्यथा इष्वशनिप्रभृतीनाम् उभयलिङ्गानां सर्वलिङ्गानां च स्त्रीत्वेपि नदीत्वं न स्यात् इष्वशनिप्रभृतीनाम् इषु शब्दः तत्र स्त्रियामपि वर्तते पुंस्यपि वर्तते इषुः इत्येव एवम् अशनिशब्दः एवं पटुशब्दः तत्र वोतो गुणवचनादित्यनेन तत्र मृदुः मृद्वी इति भवति खलु तत्र मृदुः इति यदा स्त्रियां भवति तदानीं तत्र मृदुशब्दः पुंसेपि वर्तते त्रिष्वपि सर्वलिङ्गानाम् इत्यस्ति खलु विश्वेशनिप्रभृतीनाम् उभयलिङ्गानां
मृदुः पटुः इत्यादीनां सर्वलिङ्गानां च यदा स्त्रीत्वं विवक्ष्यते तदानीं नदीत्वं न स्यात्। अतः अतः किं कर्तव्यं तत्र ह्रस्वयोस्तु नित्यस्त्रीत्वं न विशेषणीयं, किन्तु स्त्रियामित्येव विशेषणीयम्। इत्युक्ते स्त्र्याख्यौ इत्यत्र स्त्रीशब्दमात्रम् आनीय तत्र सम्बन्धः कर्तव्यः। तत्र ह्रस्वयोस्तु स्त्रियामित्येवेति विश्वादिषु अप्राप्तिमाशङ्क्य निधिह्रस्वश्च इत्यत्र नित्यस्त्रीलिङ्गा इदानीम् एतत् अत्र समापनीयं वा? तर्हि समापयामः। यदि यथा समयं मध्याह्ने भवतु।